श्रीमन्नारायणीयं दशकं 96 பகவத் விபூதயக ஞான கர்ம பக்தி யோகக ச பகவானின் பெருமை ஞான கர்ம பக்தி யோகம். ஸ்ரீஹரியே நமக. கோபிகா ஜீவனஸ்மரணம் கோவிந்த கோவிந்தா. त्वं हि ब्रह्मैव साक्षात् परमुरुमखिमन् अक्षराणाम् अकारः तारो मन्त्रेषु राज्ञां मनुरसि मुनिषु त्वं भृगुर्नारदोऽपि प्रह्लादो दानवानां पशुषु च सुरभिः पक्षिणां वैनतेयो नागानामस्य नन्तः सुरसरिदपि च स्रोतसां विश्वमूर्ते ब्रह्मण्यानां बलिस्त्वं क्रतुषु च जपयज्ञोऽसि वीरेषु पार्थो भक्तानामुद्धवस्त्वं बलमसि बलिनां दाम तेजस्विनां त्वं नास्त्यन्तस्त्वद्विभूतेर्विकसदतिशयं वस्तु सर्वं त्वमेव त्वं जीवस्त्वं प्रधानं यदिह भवदृते तन्न किञ्चित् प्रपञ्चे धर्मं वर्णाश्रमाणां श्रुतिपथविहितं त्वत्परत्वेन भक्त्या कुर्वन्तोऽन्तर्विरागे विकसति शनकैः सन्त्यजन्तो लभन्ते सत्ता स्फूर्तिप्रियत्वात्मकमखिल पदार्थेषु भिन्नेष्व भिन्नं निर्मूलं विश्वमूलं परममहमिति त्वद्विबोधं विशुद्धं ज्ञानं कर्मापि भक्तिश्रितयमिह भवत्प्रापकं तत्र तावत् निर्विन्नानाम् अशेषे विषयैः भवेत् ज्ञानयोगेऽधिकारः सक्तानां कर्मयोगस्त्वैः विनिहितो ये तु नात्यन्तसक्ताः नाप्यत्यन्तं विरक्तास्त्वयि च धृतरसा भक्तियोगो ह्यमीषाम् ज्ञानं त्वद्भक्ततां वा लघुसुकृतवशान् मर्त्यलोके लभन्ते तस्मात् तत्रैव जन्म स्पृहयति भगवन् नाकगो नारको वा आविष्टं मां तु दैवात् भवजलनिधि पोतायिते मर्त्यदेहे त्वं कृत्वा कर्णधारं गुरुमनुगुणवादायितस्तारयेताः अव्यक्तं मार्गयन्तः श्रुतिभिरपि नयैः केवलज्ञानलुब्धाः क्लिश्यन्ते तेव सिद्धिं बहुतरजनुषामन्त एवाप्नुवन्ति दूरस्थः कर्मयोगोऽपि च परमफलेनन्वयं भक्तियोगः त्वामूलादेव हृद्यस्त्वरितमयि भवत्प्रापको वर्धतां मे ज्ञानायैवाति यत्नं मुनिरपवदति ब्रह्मतत्त्वं तु शृण्वन् गाढं त्वत्पादभक्तिं शरणमयति यस्तस्य मुक्तिः कराग्रे त्वद्ध्यानेऽपीह तुल्या पुनरसुकरता चित्तचाञ्चल्यहेतोः अभ्यासादाशु शक्यं तदपि वशयितुं त्वत्कृपाचारुताभ्यां निर्विन्नः कर्म मार्गे खलु विषमतमे त्वत्कथादौ च गाढं जातः श्रद्धोऽपि कामानयि भुवनपते नैव शक्नोमि खातुं तद्भूयो निश्चयेन त्वयि निहितमना दोषबुद्ध्या भजंस्तान् पुष्णीयां भक्तिमेव त्वयि हृदयगते मंक्षु नक्ष्यन्ति संगाः कश्चित् क्लेशाजितार्थक्षय विमलमतिर्नुद्यमानो जनौघैः प्रागेवं प्राह विप्रो न खलु मम जनः कालकर्मग्रहा वा चेतो मे दुःखहेतुस्तदिह गुणगणं भावयत् सर्वकारी इत्युक्त्वा शान्तो गतस्त्वां मम च कुरु विभो तादृशीं चित्तशान्तिम् ऐ लव् प्रागुर्वशीं प्रत्यति विवशमना सेवमानश्चिरन्तां गाढं निर्विद्य भूयो युवति सुखमिदं क्षुद्रमेवेति गायन् त्वद्भक्तिं प्राप्य पूर्णः सुखतरमचरत् तद्वदुद्धूत संगं भक्तो तं संक्रिया मां पवनपुरपते हन्त मे रुन्धि रोगान् श्रीहरये नमः. गोपिका जीवनस्मरणं गोविन्द गोविन्द.